हरिः ओम्। युञ्जन्ति ब्रद्धं ब्रद्धं युञ्जन्ति युञ्जन्ति ब्रद्धमारुषमारुषं ब्रद्धं युञ्जन्ति युञ्जन्ति ब्रद्धमारुषम् ब्रद्धमारुषमारुषं ब्रद्धं ब्रद्धमारुषं चरन्तं चरन्तमरुषं ब्रद्धं ब्रद्धमारुषं चरन्तम् अरुषं चरन्तं चरन्तमरुषमारुषं चरन्तं परिपरिचरन्तमरुषमारुषं चरन्तं परि चरन्तं परिपरिचरन्तं चरन्तं परितस्थुषस्तस्थुषः परिचरन्तं चरन्तं परितस्थुषः परितस्थुषस्तस्थुषः परिपरितस्थुषः तस्थुष इति तस्थुषाः रोचन्ते रोचना रोचना रोचन्ते रोचन्ते रोचना दिवि दिवि रोचना रोचन्ते रोचन्ते रोचना दिवि रोचना दिवि दिवि रोचना रोचना दिवि दिवीति दिवि युञ्जन्त्यस्यास्य युञ्जन्ति युञ्जन्त्यस्य काम्या काम्यास्य युञ्जन्ति युञ्जन्त्यस्य काम्या अस्य काम्या काम्यास्यास्य काम्या हरि हरि काम्यास्यास्य काम्या हरि काम्या हरि हरि काम्या काम्या हरि विपक्षसा विपक्षसा हरि काम्या काम्या हरि विपक्षसा हरि विपक्षसा विपक्षसा हरि हरि विपक्षसा रथे रथे विपक्षसा हरि हरि विपक्षसा रथे हरि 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 विपक्षसा रथे रथे विपक्षसा विपक्षसा रथे विपक्षसे दिवि पक्षसा रथ इति रथे शोना धृष्णो धृष्णो शोना शोना धृष्णो नृवाहसा नृवाहसा धृष्णो शोना शोना धृष्णो नृवाहसा धृष्णो नृवाहसा नृवाहसा धृष्णो धृष्णो नृवाहसा धृष्णो इति धृष्णो नृवाहसेति नृवाहसा केतुं कृण्वन् कृण्वन् केतुं केतुं कृण्वन्न केतवे केतवे कृण्वन् केतुं केतुं कृण्वन्न केतवे कृण्वन्न केतवे केतवे कृण्वन् कृण्वन्न केतवे पेशः पेशो केतवे कृण्वन् कृण्वन्न केतवे पेशाः अकेतवे पेशः पेशो केतवे केतवे पेशो मर्या मर्याः पेशो केतवे केतवे पेशो मर्याः पेशो मर्या मर्या पेशः पेशो मर्या अपेशसे पेशसे मर्या पेशः पेशो मर्या अपेशसे मर्या अपेशसे पेशसे मर्या मर्या अपेशसे अपेशस इत्यापेशसे समुषद्भिरुषद्भिः समुषद्भिरजायथा अजायथा उषद्भिः समुषद्भिरजायथा उषद्भिरजायथा अजायथा उषद्भिरुषद्भिरजायथा उषद्भिरित्युषद्भिः अजायथा इत्याजायथा फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो
శోధించి చూడబోతే చూచి మరపు